Namaskar. The previous day we have seen the Sundaraganda Parayanam, wherein this Anjaneya Swami is searching Bhanasala where the Sita Devi is available or not. In this today, the 10th chapter in the Sundaraganda Parayana, that is the another name of Anjaneya Hanuman is called Maruti. This Maruti is feeling very much, he is felt very much about non-appearance of this Sita Devi, wherever seen, not appears. That's why this Anjaneya Swami Maruti is feeling very much. This Sundaraganda Parayana, today's Parayanam, says the chapters Marudhyudvegaha Satasya madhye bhavanasya maruti latagraham chitragrahan nishagrahan jakama sitam pradi darshanotsuko nashaivatam bhashyadi sharu darshanam sasintayamasa tato mahagavihi priyama pashyan raghunandanashyadam ध्रुवं न शीता ध्रियते यथा न मे विशिन्वतो दर्शनमेति मैथिली सा राक्षसानां प्रवरेण जानकी स्वशीलसंरक्षक तद्भराशति अनेन नूनं प्रति दुष्टकर्मणा हता भवेदार्यपते परे स्थिताः विरूपरूपा विघृता विवर्चसो महानना दीर्घविरूपदर्शनाः समीक्ष्य सा राक्षसराजयोषितो भयान् विनष्टा जनकेश्वरात्मजा सीतामदृष्ट्वा ह्यनवाप्यभौरुषं विहृद्य कालं सह वानरैश्वरं न मे अस्ति सुग्रीवसमिभागादि सुतिष्णो दण्डो बलवां च वानरः तृष्टमन्दपुरं सर्वं तृष्टा रावणयोषितः न शीता तृष्यते साद्विवृता जातो ममाष्टमः किं नु मां वानरा सर्वे गतं पश्यन्ति सङ्गताः गद्वा नत्रध्वया वीर किं कृतं तत्त्वतस्ततः अदृष्ट्वाः किं प्रवक्ष्यामि दामहं जनकात्मजम् ध्रुवं प्रायमुपश्यन्ति कालस्य व्यतिवर्णने किं वा पश्यति वृद्धं च जाम्बवानङ्गदक्षसः गदं पारं समुद्रस्य वानरश्च समागताः अनिर्वेदश्रियो मूलमनिर्वेदः परं सुखम् अनिर्वेदो हि सततं सर्वार्धेषु प्रवर्तकः करोति सबसं जन्तोः कर्म यद्धत्करोदिशः तस्मादनिर्वेदकरं यत्नं श्रेष्ठे अहमुत्तमम् इति संजिध्य भूयोऽपि विधेरुमुपचक्रमे भूयस्तावद् विशेष्यामि न यत्र विषयगृतः अतृष्टां च विशेष्यामि देशान् रावणपालितान् आप्फाणशालाः विसितास्तताः पुष्पगृहाणि च चित्रालाञ्च विसिता भूयः क्रीडागृहाणि च निष्कुडान्धररत्याच्च विमानानि च सर्वशः भूमिगृहां च सैद्यगृहान् गृहादिगृहगानभिः उत्पदन् निष्पदं चापि तिष्ठन् कच्छन् पुनः पुनः अपावृण्वं च द्वाराणि कपाटान् वकाटयन् प्रविशन् निष्पदं शापि प्रवदुन्दन् वदन्नभिः सर्वमभ्यमवकाशं च
विशशार महाकविः चतुरङ्गुलमात्रो अभिनावकाच स विद्यते रावणान्तपुरे तस्मिन् यं कविर्न जकामशः प्राकारान्धररत्याच्च वेदिकाच्छैत्यसंश्रयाः दीर्घिका पुष्करिण्यच्च सर्वं धेनोऽवलोकितं राक्षस्य विविधाकारा विरूपा विघृतास्तथा दृष्टा हनुमता तत्र नतुष्रा जनकात्मजा रूपेण प्रतिमा लोके वरा विद्याधरस्त्रियः दृष्टा हनुमता तत्र दददू राघवन्दिनी नागकन्या वरारोह पूर्णचन्द्रनिपाननाः दृष्टा हनुमता तत्र न तु सीता सुमध्यमाः प्रमध्यराक्षसेन्द्रेण नागकन्या बलादृताः दृष्टा हनुमता तत्र नशा जनकनन्दिनी सो अवश्यन्तं महाबाहु पश्यंशाञ्जवरस्त्रियः विषसादमुहुर्धीमान् हनुमान् मारुतात्मज उद्योगं वानरेन्द्राणं प्लवनं सागरस्य च व्यर्थं वीक्ष्य निरसुतच्छिन्दां पुनरुपागमत् अवतीर्य विमानाच्च हनुमान् मारुतात्मजः चिन्तामुपजगामद चोकोवहतसेदनः इति श्रीमद्रामायणे सुन्दरकाण्डे 12 सर्गः. So far the chapter number 12 describing in the Srimad Valmiki's Ramayana Sundarakanda. This is the Anjaneya Swami's another name, Maruti. He is feeling very much that Sita Devi wherever seen not appears. So he looks sad and describing about and saying about his feelingness. All now we can say this Rama mantra. Shri Rama Jaya Rama Jaya Jaya Rama, Shri Rama Jaya Rama Jaya Jaya Rama, Shri Rama Jaya Rama Jaya Jaya Rama, Shri Rama Jaya Rama Jaya Jaya Rama. जय बोल आंजनेय स्वामी की जय.